एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। गृहभूतपिशाचाश्चाद्या स्त्रैलोक्ये विचरन्ति ये दुरात् आशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगन्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेत् नरः। गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णुसर्पविभूषणः। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठ पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सत्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। गृहभूतपिशाचाश्चाद्या स्त्रैलोक्ये विचरन्ति ये दुरात् आशु पलायन्ते शिवनामाभिरक्षणात्।
पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगन्त्रयम्। Under these spotlights, I play for India. But I started just like any other girl from a small town. What's changed my story? An opportunity. An opportunity to study, to play, to dream, and to live it. If a girl like me from a small town in Sangli can dream, so can Vaishali, Kanha, Amrita and Asrita, Sachin, and many children like them. Every child deserves that opportunity to grow, to learn, to dream big. I have made my promise. Will you make your promise too, children? Join the UNICEF donor family. What spices are in this? It's lemongrass. Can you teach me? Of course. Guess which one is lemongrass? Which one of these herbs is lemongrass? The lemongrass is the bunch of stalks in the middle row, second from the left. Can you give step-by-step cooking instructions to make sakla using these ingredients? To make them, you'll need to marinate the chicken in a mixture of lemongrass, ginger, and Smart. इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णुसर्पविभूषण। घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सत्थिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वर।
रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। गृहभूतपिशाचाश्चाद्या स्त्रैलोक्ये विचरन्ति ये दुरात् आशु पलायन्ते शिवनामाभिरक्षणात्। अभयं करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगन्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठे नरः। गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णुसर्पविभूषणः। घ्राणं पातु पुरारतिर्मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठ पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकधृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः। सत्थिनी पातु दीनार्त शरणागतवत्सलः गुरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। गृहभूतपिशाचाश्चाद्या स्त्रैलोक्ये विचरन्ति ये दुरात् आशु पलायन्ते शिवनामाभिरक्षणात्। अभयं
अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगन्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत्। आनंद भाई अपने काउच को आई लव यू बोल चुके हैं।